धर्म चर्चा। श्री गुरुभ्यो नमः। लघुशब्देन्दुशेखरः अभिनवचन्द्रिका। इदानीं मनोरमो मार्धदा ईहा चेष्टा ईहा शब्दत्तिनु चेष्टा चेष्टा शब्द नेत्तु सोल्लवे इल्लडा नी सुन्ने सर फोन पडिचिया सुन्ने सर इंगे ईहा स्पृहा चेष्टा मनोरमो मार्धदा चेष्टा इत्युक्ते तत्र क्लेशः एव नास्ति। ह्यः पाठनसमये मया श्रुतं मनोरमो मार्धदा मनोरमो उमार्ध दाने खण्डने इच्छा इतिवत् मया उक्तं तथा एव मया श्रुतं। परन्तु इदानीं तावत् ईहा शब्दस्य चेष्टा इत्यर्थः वर्णितः इति कारणात् मनोरमो मार्धदा इति व्यापारः मनोरमो मार्धदा रूपचेष्टा एवञ्च दा इति व्यापारपरः एव अस्तु। खण्डनरूपव्यापारः प्रौढमनोरमायाः अथवा मनोरमोमायाः अर्धं प्रौढमनोरमारूप उमायाः अथवा प्रौढमनोरमा एव उमा उमा सदृशत्वात् उमा इत्युच्यते प्रौढमनोरमा। प्रौढमनोरमायाः अर्धभागं द्यति खण्डयति खण्डयति इति कर्तरि। कः खण्डयति इत्युक्ते चेष्टा खण्डयति। चेष्टा एव तत्र कर्त्री अस्ति। कर्ता कः इत्युक्ते चेष्टा। मनोरमोमायाः अर्धं या चेष्टा खण्डयति सा चेष्टा कथमिति उच्यते मनोरमो मार्धदा। मनोरमो मार्धदा चेष्टा यस्य इत्युक्ते यस्य लघुशब्देन्दुशेखरनामकग्रन्थस्य ईहा चेष्टा कथमस्ति मनोरमो मार्धदा अस्ति। मनोरमो मार्धदा अस्ति। तत्र कथं मार्धदा इत्यत्र मनोरमो मार्धदा चासौ चेष्टा च ईहा च मनोरमो मार्धदेहा। तत्र वदामि मनोरमो मार्धदा च असौ ईहा च मनोरमो मार्धदेहा। परन्तु विग्रहः अयं नास्ति, विग्रहः अन्यः। विग्रहः कथं वक्तव्यः मनोरमो मार्धदा ईहा यस्य सः इति वक्तव्यं। बहुव्रीहि परतया एव विग्रहः। केवलं कथं वा अन्वयः भवति तद् इति तदर्थम् उक्तवान्। मनोरमो एवञ्च यस्य ईहा यस्य लघुशब्देन्दुशेखरग्रन्थस्य चेष्टा कथमस्ति मनोरमो मार्धदा अस्ति। ईहा शब्दः स्त्रीलिङ्गः तर्हि मनोरमो मार्धदा इति शब्दोपि स्त्रीलिङ्गः स्यात्। परन्तु मनोरमो मार्धदा इत्यत्र अर्धं द्यति इति अर्धदा इति निष्पत्तिः न उक्ता। तत्र अर्धमेव उक्तम्। अर्ध अम् दो अवखण्डने धातुः उपसर्गे का प्रत्ययः। अर्ध अम् दो का
इदानीं किं भवति का इत्यत्र आतोनुपसर्गे कः इति सूत्रेण का प्रत्ययः आगतः सः षित् नास्ति अषित् एवञ्च आत् एचः उपदेशे अशिति इत्यनेन दो इत्यत्र उपदेशे एजन्तः यः धातुः तस्य आत्वं भवति अतः दो इत्यत्र ओकारस्य आत्वे दा इति भवति अर्ध अम् दा का इति भवति तदानीं किं भवति केन सूत्रेण आतोलोपः इति सूत्रेण तस्य लोपः भवति अर्ध अम् दा इति विद्यते एवञ्च ददाति इति कर्तरि एव किल उक्तम् एवञ्च ततः परं सु इति प्रत्ययः अर्धदा सु अथवा अर्धदा इत्यवस्थायामेव अर्धदा कः प्रत्ययः तत्र कः इति एवञ्च तस्य कृदन्तत्वात् प्रातिपदिकसंज्ञा सुपो धातु प्रातिपदिकयोः इति तावत् अम् इत्यस्य अर्ध अम् इत्यस्य लुक् भवति तर्हि अर्धदा इति आगतं वा तत्र किं भवति दा इत्यत्र दकारोत्तर आकारस्य लोपः एवञ्च अर्धद् का इत्यत्र अकारः अवशिष्टः ककारस्य लोपः अकारस्य योजनेन अर्धद इति भवति इदानीं शब्दः अर्धद इत्येव परन्तु ईह इति आकारान्तः अतः किं भवति अजाद्यतिष्ठाप् इति टाप् प्रत्ययः तर्हि अर्धद टाप् इति आ तदानीं पुनः किं भवति द इत्यत्र अकसवर्णे दीर्घ इति दीर्घे कृते अर्धदा इदानीमेव स्त्रीलिङ्गशब्दः प्रथमं तावत् ह्यः तावत् झटिति अर्धदा इत्येव तावत्पर्यन्तमेव उक्तं तावत्पर्यन्तं न भवति परन्तु एतावत्पर्यन्तं वक्तव्यम् अवगतं वा सर्वम् उक्तं वा अवशेषः कोऽपि अस्ति वा सर्वम् उक्तम् एवञ्च मनोरमो मार्ध द प्रातिपदिकं मनोरमो मार्धद प्रातिपदिकं ततः टापि मनोरमो मार्धदा इति स्त्रीलिङ्गशब्दः मनोरमो मार्धदा चासु ईह च इति केवलम् उक्तं तथा न वक्तव्यं वस्तुतः मनोरमो मार्धदा ईह यस्य सः इति बहुव्रीहिः तदानीं पुनः तत्र सन्धिः भवति मनोरमो मार्धदेहा तदानीं किं भवति गोस्त्र्योरुपसर्जनस्य इति ह्रस्वः किं कारणं बहुव्रीहिसमासः अतः मनोरमो मार्धदेहः देहः लघुशब्देन्दुशेखरः तस्य द्वितीया मनोरमो मार्धदेहम् इत्येवं सर्वं जातं वा अथवा मनोरमो मायाः अर्धं द्यति खण्डयति इति मनोरमो मार्धदा ह्यः तावत् खण्डयति इत्यत्र तावत् कर्तरिका प्रत्ययः परन्तु मया किं चिन्तितं खण्डने ईहा इति ग्रन्थकर्तुः अभिप्रायः वा इति मया श्रुते सति एवमेव किमर्थम् एवं वदति अयं तत्र अन्वयः न भवति एवञ्च खण्डने इच्छा विद्यते इति एवं वदति वा तर्हि खण्डने इति सप्तमी स्यात् किल परन्तु अत्र कथम् अस्ति तादृशी ईह इति विद्यते कथम् इति चिन्तयन् आसम् अहं परन्तु इदानीं समीचीनम् अवगतं वा मनोरमो मायाः अर्धं द्यति खण्डयति मनोरमो मार्धदा आतोनुपसर्गे कः इति का प्रत्ययः तादृशी ईहा यस्य तादृशी इत्युक्ते पुनः तत्सर्वं वक्तव्यं मनोरमो मार्धदा ईहा मार्धदा इति कथनार्थं तावत् एतत् सर्वं वक्तव्यम् आकारस्य लोपः अजद्यश्च सर्वं वक्तव्यम् एतेन मनोरमा शेखरयोः परस्परगतार्थत्वं परस्परमगतार्थत्वं सूचितम् एवञ्च परस्परम् अगतार्थौ एतौ ग्रन्थौ इति तद् अगतार्थत्वं ग्रन्थयोः सूचितं किञ्च मनोरमोक्त असम्मतार्थानां खण्डनं च सूचितम् मनोरमोक्त
अथवा मनोरमोक्त उमाशब्दः मास्तु मनोरमोक्त मनोरमायां प्रौढमनोरमायाम् उक्तानाम् असम्मतार्थानां खण्डनं च सूचितं खण्डनमपि भवति अगतार्थत्वमपि भवति ततः वदति मनोरमा इत्युक्ते पत्नी किल पत्न्याः सर्वं स्वीकरोति किल जनः कोऽपि मनोरमायाः अर्धं त्यजति वा सम्पूर्णमेव किल गृह्णाति इति चेत् वदति तथा न स्वस्त्र्युक्तानां स्वस्त्री उक्तानां स्वस्य या स्त्री विद्यते भार्या तया उक्तानाम् अपि असम्मतानां खण्डनं सम्मतानां ग्रहणं च लोके दृश्यते दृश्यते वा न वा इति न जानीमः सर्वत्र न दृश्यते एव वस्तुतः ग्रन्थकाराः मध्ये एवं बलात् ब्रूयुः பிரசித்தம் தானே சொன்ன உபன்யாசம் மூலமாக கவனிக்கணும் நீங்கள் எல்லாரும் வந்து லோக பிரசித்தமான விஷயமா ஆச்சேன்னு போது உன்னை கட் பண்ணி உன்னை டைவெர்ட் பண்ணி இப்படி கொண்டு வந்துடுவா ஓ ஆமாம் இல்லைன்னு வா அப்படி வா தரையை போட்டு விஷயத்தை மறைச்சிடுறதுக்கு இவரும் நான் அடிக்கடி சொல்கிறேன்னா இல்லையா சொல்கிறார் இப்போ வதத்தி ஸ்வஸ்திரியுக்தானாம் சம்மதானாம் கிரகணஸ்ய ஸ்வஸ்திரியுக்தானாம் அசம்மதானாம் கண்டனஸ்ய ச லோகே தர்ஷனாத்துன்ட்டாரு டிமாண்ட் பண்ணிட்டா போனோடனே இது மேலே டெக்ஸ்ட்டு ஓடாது அவன் எதிர்க்க வந்து அப்படிலாம் ஒன்றும் இல்லைன்னு அவன் புசுக்குன்னு உனக்கு இத்தனை அடுக்கின பாரு இது எல்லாம் கீழே இறக்கிடணும் அதெல்லாம் இல்லைன்னா அவன் டெக்ஸ்ட்டை சொல்ல ஒத்துப்பான் நல்லா கவனிக்கிறீங்க அவளே என்ன பண்ணுவான் ஸ்வக்ரந்தோக்தான ததா ஏவ பாஷே ததா ஏவ வாச்சஸ்பதி மிஸ்ராக வதந்தி ததா ஏவ பாஷே இது அவா சொல்லுவான் அங்கே வந்து அதான் விஷயம் அங்கே ஒரு லெவலுக்கு எங்கள் ஆத்திர சொன்னால் ரைட்டு உங்கள் ஆத்திர சொன்னால் உங்காத்திரையா இது எங்கே லூப் ஹோல் இருக்குன்றது நம்ம சாஸ்திரக்காரர்கள் கவனிச்சுக்கணும் வேறு ஒன்றும் இல்லை ஸ்வஸ்திருக்தானாம் ஸ்வஸ்திரீ உக்தானாம் சம்மதானாம் கிரகணஸ்ய அசம்மதானாம் खण्डनस्य च लोके दर्शनात् ईश्वरपक्षे च मनोरमा मनोहरा या उमा सैव अर्धदेहः यस्य लघुशब्देन्दुशेखरः इति ईश्वरः तत्र शब्दः एव इन्दुः अस्ति इन्दुः कथमस्ति शब्दसदृशः अस्ति इन्दुः कथं शब्देन सदृशः इत्युक्ते शब्दः अपि अर्थविषयकबोधं जनयति इन्दुः अपि अर्थविषयकप्रकाशं जनयति अर्थं बोधयति इन्दुः अपि स्वप्रकाशद्वारा एवञ्च इन्दुः शब्दसदृशः अतः शब्दः एव इन्दुः यस्य सः यस्य शिवस्य इन्दुः शिवस्य इन्दुः कः शब्दः एव शब्दः कथम् इन्दुः अन्यः किल अथवा न इन्दुः शब्दसदृशः इति कारणात् इन्दुः एव शब्दः इत्युच्यते अवगतं वा इन्दुः एव शब्दः यस्य शब्दः एव इन्दुः शेखरं यस्य शब्दः एव इन्दुः शब्देन्दुः शेखरं यस्य लघुश्चासौ शब्देन्दुश्च लघुशब्देन्दुः शेखरं यस्य शिवस्य शेखरं शिरोभूषणम् अस्ति किमस्ति लघुशब्देन्दुः इत्युक्ते शेखरं किमस्ति इन्दुः अस्ति स च इन्दुः कथमस्ति लघुः अस्ति पुनः सः इन्दुः कथमस्ति शब्दतुल्यः अस्ति अतः सः शब्दः इत्युच्यते एवञ्च शब्दतुल्यः लघुः इन्दुः एव शिवस्य शेखरं विद्यते शिरोभूषणं विद्यते लघुशब्देन्दुशेखरं तनुते शिवं प्रकाशयति शिवपक्षे मनोरमोमार्धदेहम् इत्युक्ते लघुशब्देन्दुशेखरः कः शिवः एव किल सः कथमस्ति मनोरमा या उमा अस्ति सा एव अर्धदेहः अस्ति यस्य
ईश्वरपक्षे मनोरमा मनोरमा नाम ग्रन्थः न मनोहरा मनोहरा या उमा सैव अर्धदेहः यस्य इत्यर्थः अवगतं लघुशब्देन्दुशेखरमिति ग्रन्थपक्षे लघवः ये शब्दाः ते एव यः इन्दुः तस्य शेखरः प्राधान्येन कथनमत्र इत्यर्थः ग्रन्थपक्षे लघु इदानीं तावत् ईश्वरपक्षे लघुशब्देन्दुशेखरशब्दस्य व्युत्पत्तिः दर्शिता ग्रन्थपक्षे कथं ग्रन्थपक्षे लघवः ये शब्दाः तत्र लघुपदार्थस्य शब्दपदार्थे अन्वयः प्रथमं तावत् लघुपदार्थस्य इन्दौ अन्वयः इदानीं शब्दे अन्वयः लघवः ये शब्दाः ते लघुशब्दाः ते एव यः इन्दुः ते लघुशब्दाः एव इन्दुः सन्ति इन्दुः इति एकवचनं शब्दाः इति तावत् बहुवचनं प्रायः अस्माभिः तथा न उच्चार्यते उच्चारणवेलायां सङ्कोचः अस्माभिः साधु वा असाधु वा इति सङ्कोचः अनुभूयते परन्तु अयं ग्रन्थकारः किं वदति ग्रन्थपक्षे लघवः ये शब्दाः ते एव यः इन्दुः तस्य शेखरः इत्युक्ते शब्दाः एव इन्दुः सन्ति इत्युक्ते इन्दुसदृशाः इन्दुः इत्युक्ताः किमर्थम् अयम् इन्दुः इति वदति इत्युक्ते शब्दाः बहवः भवितुमर्हन्ति इन्दुः एकः एव किल अतः अयं न जानाति किमिति जूपिटर् मध्ये 11 इन्दवः सन्ति इति न जानाति अतः एक एव इन्दुः इति कृत्वा जूपिटर् मध्ये एव किल इन्दुत्रयं वा कुत्र कस्मिन् ग्रहे 11 इन्दवः इति कुत्र प्लूटो वा कुत्रापि अस्ति भवतु अनेक इदानीं तावत् ग्रन्थपक्षे लघवः ये शब्दाः ते एव यः इन्दुः ते एव इन्दुः सन्ति एवञ्च लघुशब्देन्दुः लघुशब्दाः एव इन्दुतुल्याः सन्ति अतः अब तुल्यशब्द पठदा नमगे ओटरदु लघुशब्दाः एव इन्दुतुल्याः इति कृत्वा ते लघुशब्दाः इन्दुः इत्येव उच्यन्ते एवञ्च लघुशब्दाः एव इन्दुः लघुशब्देन्दोः तत्र शेखरः अस्ति अयं ग्रन्थः इत्युक्ते इदानीं यद्यपि इन्दुशब्दः श्रूयते तथापि इन्दुशब्दार्थस्य न प्राधान्यम् अपि तु शब्दशब्दार्थस्य एव प्राधान्यम् अवगतं वा एवञ्च अहम् एवं वदामि इन्दुसदृशानां लघुशब्दानाम् अयं ग्रन्थः शेखरः अस्ति प्रधानः अस्ति इति तात्पर्यं परन्तु विग्रहकथनवेलायां लघवः किमित्युक्तं लघवः ये शब्दाः लघुशब्दाः ते एव यः इन्दुः इत्युक्ते लघुशब्देन्दुः इति एकवचनं श्रूयते परन्तु बहु तत्र अन्तर्भूतः यः शब्दाः इति शब्दः तदर्थस्य एव प्राधान्यं लघुशब्दानाम् इन्दुसदृशानाम् अयं ग्रन्थः शेखरः अस्ति प्रधानः अस्ति ईश्वरपक्षे ग्रन्थपक्षे लघवः ये शब्दाः तयेव यः इन्दुः तस्य शेखरः प्राधान्येन कथनमत्र इत्यर्थः ईश्वरपक्षे लघुशब्दाः इव इन्दुः अस्ति मया तावत् अन्यथा उक्तं तत्र शब्दः एव इन्दुः इति मया उक्तं शब्देन्दुः इति उक्त्वा लघुपदार्थस्य इन्दुपदार्थे अन्वयः मया प्रदर्शितः यतः इन्दुः वस्तुतः लघुः अस्ति तत्र शिवस्य शिरसि अयं तावत् अन्यथा वदति लघुशब्दाः इति लघुपदार्थस्य शब्दपदार्थे एव अन्वयः भवतु लघुशब्दाः
लघुशब्दाः इव इन्दुः अस्ति लघुशब्दाः यथा वा लघवत् तत्र लाघवं विद्यते तादृशलाघवं कुत्र विद्यते इन्दौ अस्ति अतः लघुशब्दः इव इन्दुः सः लघुशब्देन्दुः तमालः इव श्यामः तमालश्यामः तद्वत् लघुशब्दः इव इन्दुः लघुशब्देन्दुः शेखरः शिरोभूषणं यस्य शिवपक्षे अर्थप्रकाशकत्वं समानः धर्मः मया उक्तम् एतेन अस्मिन् ग्रन्थे अर्थबाहुल्यमेव न शब्दबाहुल्यम् इति सूचितम् तत्र मया तावत् लघुपदार्थस्य इन्दुपदार्थे अन्वयः प्रदर्शितः अयं ग्रन्थकारः व्याख्याकारः किं चिन्तयति लघुपदार्थस्य शब्दपक्षे एव पक्षद्वयेपि अन्वयः अस्तु तर्हि लाघवं कुत्र भवति शब्दे एव पक्षद्वयेपि यदि लाघवं शब्दे अस्ति तर्हि तत्र ग्रन्थे शब्दाः न भवेयुः शब्दाः लघवः एव परन्तु अर्थाः बहवः अर्थबाहुल्यम् एतेन अस्मिन् ग्रन्थे अर्थबाहुल्यमेव न शब्दबाहुल्यम् इति सूचितम् तदनन्तरम् उपरि ग्रन्थसमाप्ति एतावत्पर्यन्तं मङ्गलश्लोकत्रयं ग्रन्थसमाप्ति ग्रन्थप्रचारादि प्रतिबन्धक दुरितप्रशमाय समुचित ऋषित्रय नमस्काररूपं मङ्गलमाचरन् शिष्यशिक्षायै व्याख्यातृश्रोतॄणाम् अनुषङ्गतो मङ्गलाय च निबध्नाति मुनित्रयमिति एतावत्पर्यन्तम् अस्माभिः किं दृष्टं मङ्गलश्लोकः किमर्थं क्रियते ग्रन्थसमाप्त्यर्थं मङ्गलश्लोकस्य किं ग्रन्थसमाप्तिः एव फलं न विघ्ननिवृत्तिपूर्वकं ग्रन्थपरसमाप्तिः मङ्गलस्य तावत् विघ्नसमाप्तिः एव फलम् इति किञ्चित् मतं मङ्गलस्य तावत् समाप्तिः एव फलम् इति किञ्चित् मतं विघ्नसमाप्तिद्वारा विघ्नध्वंसद्वारा समाप्तिः फलम् इति केचन तत् सर्वे अङ्गीकुर्वन्ति तद्वदति ग्रन्थसमाप्ति न केवलं ग्रन्थसमाप्तिः ग्रन्थप्रचारः विद्यते किल ग्रन्थः कृतः परन्तु ग्रन्थस्य प्रचारः न आसीत् कोऽपि ग्रन्थं न जानाति अतः कोऽपि न पठति किं कारणं महान् विघ्नः जातः अतः न केवलं ग्रन्थसमाप्त्यर्थम् अपि तु ग्रन्थप्रचारार्थमपि ग्रन्थप्रचारः जातः वाट्सप् मध्ये बहु वयं तावत् प्रतिदिनं वीडियो प्रसारयामः कोऽपि न पश्यति प्रसारः क्रियते परन्तु न पठति परन्तु पठनमपि स्यात् अतः आदिशब्दमपि अयं प्रयुङ्क्ते ग्रन्थसमाप्तिः ग्रन्थप्रचारः आदि इति उक्तत्वात् अन्यत् किं पठनम् इति सर्वं स्वीक्रियताम् ग्रन्थसमाप्ति ग्रन्थप्रचारादि प्रतिबन्धक तत्र सर्वत्र यद्यत् प्रतिबन्धकं विद्यते प्रतिबन्धक दुरित किमर्थं तत्र प्रतिबन्धः किमर्थं जातः पापमस्ति एवञ्च प्रतिबन्धकं किम् इत्युक्ते पापमेव दुरितमिति उच्यते एवञ्च मूलभूतस्य नाशे तावत् पापस्य नाशे सति विघ्नः न भवति कस्मिन् विषये ग्रन्थसमाप्तिविषये वा भवतु ग्रन्थप्रचारविषये वा भवतु उपन्यासश्रवणविषये तत्र सर्वत्र लघुशब्देन्दुशेखर उपन्यासः तत्र यदि विघ्नः जायते किं कारणं पापं विद्यते तर्हि मूलपर्यन्तं गच्छति अयं पापप्रशमनपर्यन्तं गच्छति एवञ्च मङ्गलेन किं गच्छति पापं व्यपगच्छति ग्रन्थसमाप्ति ग्रन्थप्रचारादि प्रतिबन्धक दुरितप्रशमाय किं करोति समुचित ऋषित्रय नमस्काररूपं मङ्गलम् आचरन् मङ्गलं च कीदृशं मुनित्रयम् इति मुनित्रयनमस्कारः मुनित्रयनमस्कारः किमर्थः इत्युक्ते सः कुत्र मुनित्रयं नमस्कृति इति विद्यते किल तस्य एतद् व्याख्यानं लघुशब्देन्दुशेखरः मुनित्रयं किमर्थं मुनित्रयनमस्कारः तदेव उचितं भोः समुचित ऋषित्रय नमस्काररूपं मङ्गलं त्रिविधं नमस्काररूपं मङ्गलं प्रसिद्धं
भवतु ग्रन्थप्रणयनात् प्राक् सर्वम् ईश्वरनमस्कारं कुट्टनं दोर्भिकरणम् एतत् सर्वं कृत्वा किमर्थं तत्र आगत्य सभायाम् आगत्य तत्र गुरुनमस्कारं करोति अयं सारि किमर्थम् एतत् सर्वम् अतः अत्र किमर्थं क्रियते निबध्नाति इति पृष्टे शिष्यशिक्षायै एवञ्च शिष्याः अपि एवमेव भाविकाले ग्रन्थप्रणयनसमये मङ्गलं कुर्युः आदौ इति तदर्थं शिष्यशिक्षा इति शिष्यशिक्षा किमर्थं बहिः भवतु हे अहं तावत् इदानीं मङ्गलं कृत्वा एव ग्रन्थं लिखितुं प्रभवामि त्वमपि एवं कुरु इति ग्रन्थात् बहिः वदतु ग्रन्थमध्ये पुनः शिष्यशिक्षा इति तावत् इति फलकथनं न पर्याप्तम् इति चिन्तयति नागेशः तर्हि तदर्थं किञ्चित् उत्तरं देयं सः चिन्तयति सत्यं साक्षात् शिष्यं वक्तुं प्रभवति परन्तु अस्य ग्रन्थस्य यदि कालान्तरे तत्र शतात् वर्षेभ्यः अनन्तरं कश्चन यदि व्याख्याकारः सः न जानाति किल एकः नागेशः स्वकीयशिष्यं साक्षात् उक्तवान् तत्तावत् शतवर्षात् अनन्तरं यः आगतः सः वर्षेभ्यः अनन्तरं यः सः कथं जानाति अतः तत्र व्याख्याता अपि जानीयात् श्रोतारः अपि जानीयुः एवञ्च व्याख्यातॄणां श्रोतॄणां तेषामपि एवं शिक्षा भवति न केवलं शिक्षा तेषामपि मङ्गलं भवेत् यदि ग्रन्थात् बहिः अहं मङ्गलं करोमि तर्हि शिष्यशिक्षा भवति दुरित उपशमनं भवति परन्तु व्याख्यातृ शिक्षणं न भवति व्याख्यातृमङ्गलं न भवति श्रोतृ शिक्षा न भवति श्रोतृमङ्गलं न भवति एतत् सर्वमेव मङ्गलस्य अत्र योजने फलम् इति वदति ग्रन्थसमाप्ति ग्रन्थप्रचारादिप्रतिबन्धकदुरितप्रशमनाय समुचित ऋषित्रयनमस्काररूपं मङ्गलमाचरन् शिष्यशिक्षायै व्याख्यातृश्रोतॄणाम् अनुषङ्गतो मङ्गलाय च तर्हि इदानीम् उभयोः मध्ये किं प्रधानं तद्वद तत्र मङ्गलकरणस्य एवं दुरित उपशमनं प्रधानं फलं वा व्याख्यातृश्रोतॄणां मङ्गलं तत् प्रधानं फलं वा इति ननु ग्रन्थपरसमाप्तिः एव प्रधानं फलं व्याख्यातॄणां मङ्गलं भवतु श्रोतॄणां मङ्गलं भवतु इति तावत् आनुषङ्गिकं फलम् अनुषङ्गतः मङ्गलाय च निबध्नाति मुनित्रयम् इति नागेशः तस्य व्याख्यां करोति किमिति व्याख्यातृश्रोतॄणाम् इति किमर्थं नागेशः तथा वदति न चात्र आनङ्कृत इति आनङा भवितव्यम् इति वाच्यं पूर्वोत्तरपदयोः विद्यायोनिसम्बन्धवाचिनोरेव तत्र ग्रहणेन श्रोत्रशब्दस्य तद्वाचकत्वाभावात् तदप्राप्तेः कुत्र व्याख्यातृश्रोतॄणाम् इति विद्यते किल तत्र आनङ्कृतो द्वन्द्वे इति विद्यते किल आनङ् आदेशः भवति मातापितरौ इति विद्यते मातृशब्दस्य आनङ् भवति मातापितरौ इति भवति तद्वत् अत्रापि व्याख्यातृश्रोतॄणाम् इत्यत्र ऋतः व्याख्यातृश्रोतॄणाम् इति द्वन्द्वसमासः आनङ् ऋतः द्वन्द्वे व्याख्यातृ इति ऋदन्तः विद्यते आनङादेशेन भवितव्यम् इति पृच्छति न च अत्र आनङ्कृत इति आनङा भवितव्यम् इति वाच्यं पूर्वोत्तरपदयोः विद्यायोनिसम्बन्धवाचिनोरेव पूर्वोत्तरपदे कथं तत्र भवेताम् इति पृष्टे विद्यायोनिसम्बन्धवाचकौ स्याताम् इत्युक्ते तत्र योनिसम्बन्धः स्यात् अथवा विद्यासम्बन्धः स्यात् योनिसम्बन्धः नाम जन्मसम्बन्धः मातापितरौ इत्युक्ते यः प्रयोक्ता विद्यते तस्य मातृशब्दार्थेन पितृशब्दार्थेन च कः सम्बन्धः योनिसम्बन्धः जन्मसम्बन्धः विद्यते अतः तदा एव आनङादेशः भवति अत्र तावत् व्याख्यातृश्रोत्रोः किं नास्ति श्रोत्रोः किं नास्ति
विद्यासम्बन्धः अपि नास्ति योनिसम्बन्धः अपि नास्ति विद्यासम्बन्धः इत्युक्ते गुरुशिष्यपरम्परा पूर्वोत्तरपदयोः विद्यायोनिसम्बन्धवाचिनोरेव तत्र ग्रहणेन श्रोत्रशब्दस्य तद्वाचकत्व अभावात् तत्र व्याख्यातृशब्दस्यापि कथञ्चित् तद्वाचकत्वं भवति विद्यासम्बन्धः इत्युक्ते कश्चन ग्रन्थं गृहीतवान् तस्य अहं शिष्यः व्याख्यातृत्वेन अहं शिष्यः इत्येवं किञ्चित् वक्तुं शक्नुमः अत्र तथा न श्रोतृविषये तथा न एवञ्च पूर्वपदं यद्यपि कथञ्चित् विद्यासम्बन्धवाची भवितुमर्हति तथापि उत्तरपदस्य तद्वाचित्वं न भवति किं नास्ति श्रोत्रशब्दस्य तद्वाचकत्वाभावात् तदप्राप्तेः समुचित इति किमर्थं समुचित ऋषित्रय தப்புடா இதெல்லாம் இங்கே பாருங்க வா சமுச்சித்தன்ற பதம் வந்து கீழே வருது மேலே வருது வியாக்கியாத்திர ஸ்ரோத்துன்ற பதம் கீழே வருது அப்போ இது எங்கே வரணும் இது மேல் இது முன் வரி இருக்கணும் பின் வரி இருக்கணும் புரிஞ்சுதா மாறிடுது பிரதி அப்போ என்ன தாளப்பத்திரம் மாறிட்டு இருக்கோம் இந்த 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 வரி வரைக்கும் ஒரு தாளப்பத்திரத்தில் இருக்கும் இது வேறு தாளப்பத்திரம் இருக்கும் அது முன்பின் மாறும்போது இல்லையா அப்படி தானே வரும் சமுச்சித இது சமுச்சித ரிஷித்ரய நமஸ்கார ऋषयः तावत् मनुष्याः एव किल तेषां नमस्कारः कथं वा मङ्गलकं भवति तद्वदति यद्यद्विभूतिमत् सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् इति गीतावचनेन मुनित्रयस्य व्याकरणकर्तृत्वेन ईश्वरांशत्वात् इति भावः ईश्वरस्य नमनं नमस्कारः तावत् मङ्गलाय भवति मुनित्रयनमस्कारः मुनित्रयं तावत् मनुष्य रूपमेव किल मनुष्यसमुदायः एव किल तत् कथम् इति पृच्छति सः गीतावाक्यम् उद्धरति यद्यत् विभूतिमत् सत्त्वं यद् लोके यद्यत् विशिष्टं किञ्चित् दृश्यते तत्सर्वम् ईश्वरस्य अंशः इति अस्माभिः अवधेयम् अस्माकं नास्ति अस्मदपेक्षया किञ्चित् ज्ञानम् अधिकं दृश्यते तर्हि ईश्वरस्य वयं वदामः ईश्वरानुग्रहः अस्ति अस्मदपेक्षया कश्चन किं वस्तुतः धनिकः अस्ति कुरुतोचकाण्डाः ईश्वरस्य अनुग्रहः अस्ति इति वदामः एवञ्च विभूतिमत् विभूतिः नाम ऐश्वर्यम् ऐश्वर्यविशिष्टं सत्त्वं द्रव्यं लोके यद्यत् विद्यते श्रीमत् तत्र श्रीमद्विशिष्टं विद्यते वयं सर्वेपि श्रीमन्तः एव किल श्रीमान् इति वदन्ति किल ऊर्जितमेव च तत्र बलयुक्तं च विद्यते तद्देव अवगच्छत्वं त्वं तत्सर्वम् अवगच्छ किमिति मम तेजोंशसम्भवं मम तेजसः सम्पूर्णस्य कश्चन अंशः तत्र आगतः इत्युक्ते मुनित्रये ईश्वरस्य अंशः आगतः यतः अस्माभिः तादृशं व्याकरणं वा वार्तिकं वा भाष्यं वा कर्तुं न शक्यते अस्माभिः अतः ईश्वरस्य अंशः अतः ईश्वरांशत्वात् नमस्कारः मङ्गलाय भवत्येव इति गीतावचनेन मुनित्रयस्य व्याकरणकर्तृत्वेन ईश्वरांशत्वात् इति भावः बलवत्वात् इति कुत्र अस्ति बलवत्वात् भवतु मङ्गलाय च निबध्नाति मुनित्रयेण कारकविभक्तेः बलवत्वात् द्वितीया इति विद्यते तत्र किम् अस्ति मुनित्रयं नमस्कृत्य इति विद्यते तत्र नमः इति पदं तावत् मध्ये विद्यते नमस् इति तावत् मुनित्रयपदार्थेन अपि तत्र सम्बन्धः भवितुम् अर्हति नमस्कृ इति कृ धात्वर्थेनापि सम्बन्धः भवति नमस्कृ नमस् इति एतत् पूर्वक कृ धातुः कृ धातुः किं नमस्परसोः गत्योः किं का संज्ञा भवति गतिसंज्ञा भवति वा गतिसंज्ञा पूर्वमेव अस्ति किल नमस्परसोः गत्योः इति विद्यते किल नमस् इति उपपदमेव पुरः इत्यव्ययम् इति उभयोः कृ धातुना सह यदा योगः भवति तदानीं सकारादेशः अनेन सूत्रेण धीयते
गत्योः संज्ञा इति त्वया उक्तं किल अतः इदानीं कुत्र अस्ति नमस्कृत्य इति विद्यते वस्तुतः किं स्यात् नमस्कृ इत्युक्ते तत्र नमस्सकारस्य ससजुषो रुहितुरुत्वं नमर् खरवसानयोर्विसर्जनीयः इति विसर्गः प्राप्तः विसर्गे प्राप्ते नमस्पुरसोः गत्योः इति पुनः तावत् विसर्गं बाधित्वा किं भवति सर्गं भवति तर्हि रेपस्य स्थाने सत्त्वे कृते नमस्कृ इत्येव भवति इदानीं तावत् नमस्कृत्य इति विद्यते नमस्कृत्य इत्यत्र नमस्काररूपव्यापारः नमस्काररूपव्यापारे मुनित्रयं कथम् अस्ति कर्मकारकं विद्यते अतः कर्मणि द्वितीया इति द्वितीया इति एकः अन्यः कः प्राप्तः चतुर्थी विभक्तिः प्राप्ता उपपदविभक्तिः समीपे उच्चार्यमाणं पदम् उपपदं नमस् इति समीपे उच्यते तत्र नमस्कारः केषां नमस्कारः नमस् इत्यनेन किम् उच्यते नमस्कारः तत्र नमस्कारे उद्देश्यभूताः के इत्युक्ते मुनित्रयमेव एवञ्च तादृशनमस्कारपदार्थेन मुनित्रयस्य सम्बन्धः भवति एवञ्च समीपे उच्चार्यते तच्च पदम् उपपदविभक्तिः नमस्वस्ति स्वाहा इति सूत्रेण तत्र चतुर्थी प्राप्ता उभयमपि भवति परन्तु ग्रन्थकारः मुनित्रयम् इति द्वितीयाम् एव वदति यदि द्वितीया तर्हि तत्र कर्म द्वितीया विभक्तिः तावत् कारकविभक्तिः कर्मणि द्वितीया तत्र कर्मरूपकारकं निमित्तीकृत्य विभक्तिः भवति इति कारकविभक्तिः चतुर्थी तावत् मुनित्रयस्य सम्प्रदानसंज्ञा विद्यते इति कृत्वा चतुर्थी न भवति नमस् इति अनेन योगः सम्बन्धः विद्यते इति कृत्वा चतुर्थी भवेत् किञ्च चतुर्थ्याः कः अर्थः इत्युक्ते सम्बन्धः एव अर्थः सम्प्रदानं न अर्थः चतुर्थी विभक्तेः सम्प्रदानं न अर्थः मुनित्रयसम्बन्धः नमस्कारः शिवाय नमः शिवसम्बन्धः नमस्कारः तावदेव तद्वदेव किल अत्र चतुर्थी स्यात् किमर्थं द्वितीया प्रयुक्ता इति तदानीं वदति कारकविभक्तेः बलवत्वात् द्वितीया उभयप्राप्तौ न उपपदविभक्तेः कारकविभक्तिर्वणीयसी उपपदविभक्त्यपेक्षया एवं न्यायः विद्यते अतः तत्र बलवत्वात् द्वितीया विभक्तिः भवति तद्वदति बलवत्वादिति न च विभक्तिशब्दस्य स्त्रीलिङ्गेन तत्सामानाधिकरण्यात् बलवतीत्वात् इत्यपेक्षितम् इति वाच्यं कृत्तद्धितसमासैः सम्बन्धाभिधानं भावप्रत्ययेन इति सिद्धान्तेन बलसम्बन्धस्यैव प्रतीत्या तस्य स्त्रीपुरुषसाधारण्येन बलवच्छब्दात् त्वप्रत्ययेऽपि दोषाभावात् अथ एव पृथिव्याः गन्धवत्वं लक्षणमित्यादि प्रयोगाः सङ्गच्छन्ते इति एकः प्रश्नः प्रयोगविषये इत्युक्ते कारकविभक्तेः बलवत्वात् द्वितीया इति वाक्येन यः अर्थः उक्तः तदर्थविषये न विचारः शब्दप्रयोगविषये विचारः अवगतं कारकविभक्तेः बलवत्वात् इति कथम् उक्तं कारकविभक्तेः बलवतीत्वात् इति किल वक्तव्यं कारकविभक्तिः बलवती बलवत्याः भावः बलवतीत्वं तस्मात् बलवतीत्वात् कारकविभक्तिः बलवती कारकविभक्तेः बलवत्वं कारकविभक्तेः एवं न कारकविभक्तिः बलवती कारकविभक्तेः बलवतीत्वं तस्मात् कारकविभक्तेः बलवतीत्वात् इत्येव किल वक्तुं कारकविभक्तेः बलवत्वात् इति नागेशः कथं वा प्रयुङ्क्ते इति चेत् तद्विषये किञ्चित् वदति